गरुडपञ्चाशत् श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि परव्यूहवर्णकः अङ्गेष्वानन्दमुख्यश्रुतिशिखरमिलद्दण्डकं गण्डपूर्वम् प्रागेवाभ्यस्य षट्सु प्रतिदिशमनघं यस्य शुद्धास्त्रबन्धाः पक्षिव्यत्यस्तपक्षिद्वितयमुखपुटप्रस्फुटोदारतारम् मन्त्रं गारुत्मतं तं हुतवहदयिताशेखरं शीलयामः अङ्गेष्वानन्दमुख्यश्रुतिशिखरमिलद्दण्डकं गण्डपूर्वम् प्रागेवाभ्यस्य षट्सु प्रतिदिशमनघं यस्य शुद्धास्त्रबन्धाः पक्षिव्यत्यस्तपक्षिद्वितयमुखपुटप्रस्फुटोदारतारम् मन्त्रं गारुत्मतं तं हुतवहदयिताशेखरं शीलयामः वेदस्वार्थाधिरूढो बहिरबहिरभिव्यक्तिमभ्येति यस्यां सिद्धिस्सान्कर्षणी सा परिणमति यया सापवर्गत्रिवर्गा प्राणस्य प्राणमन्यं प्रणिहितमनसो यत्र निर्धारयन्ति प्राची सा ब्रह्मविद्या परिचितगहना पातु गारुत्मदीनः नेत्रं गायत्रमुचे त्रिवृदिति च शिरो नामधेयं यजूंषी छन्दांस्यङ्गानिधिष्ण्यात्मभिरजनिशभैर्विग्रहो वामदेव्यम् यस्य स्तोमात्मनोऽसौ बृहदितरगरुत्तादृशाम्नाय पुच्छः स्वाच्छन्द्यं नः प्रसूतां श्रुतिशतशिखराभिष्टुतात्मा गरुत्मान् योऽयं धत्ते स्वनिष्ठं वहनमपि वरं स्पर्शितो येन यस्मै यस्माद्यस्याः वश्रीर्विदधति भजनं यत्र यत्रेति सन्तः प्रायो देवस्य इत्थं हरिगरुडभिदा कल्पितारोहवाः स्वाभाव्यस्वात्मभव्यः प्रतिशतशकुनिर्ब्रह्म सब्रह्मतां नः एको विष्णोर्द्वितीयस्त्रिचतुरविदितं पञ्चवर्णीरहस्यम् षाड्गुण्यस्मेरसप्तस्वरगतिरणिमाद्यष्टसम्पन्नवात्मा देवो दर्वीकरारिर्दशशतनयनारातिसाहस्रलक्षैः विक्रीडत्पक्षकोटिर्विघटयतु भयं वीतसङ्ख्योदयो नः सत्याद्यैः सात्वतादिप्रथितमहिमभिः पञ्चभिर्व्यूहभेदैः।